राम राम सर्वेभ्यः। वेलकम टू क्लास 12 ऑफ भागवत भाव। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट्, तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा, धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। Today we will be beginning with Prahlada Stuti. We have completed Bhishma Stuti last time. We will go with Prahlada Stuti and then the Gajendra Stuti and Dhruva Stuti. So we will begin. It is in the 7th Skandha. Those who are using the books, you can see the Skandha and chapter name on the slide itself. It is in the 7th Skandha, 9th Adhyaya. Saptama Skandhe, Navamodhyayah, Ashtama Shloka. Okay, the 8th verse in the 9th Adhyaya of the 7th Skandha. That is where Prahlada Stuti begins. Okay, we will begin with that. Prahlada Uvacha. प्रह्लाद उवाच प्रह्लाद उवाच ब्रह्मादयः सुरगणाः ब्रह्मादयः सुरगणाः मुनयोऽथ सिद्धाः मुनयोऽथ सिद्धाः सत्त्वैकतानमतयः सत्त्वैकतानमतयः वचसां प्रवाहैः नाराधितुं पुरुगुणैः अधुनापि पिप्रुः किं तोष्टुमर्हति समे हरिरुग्रजातेः ब्रह्मादयः सुरगणाः मुनयोऽथ सिद्धाः सत्त्वैकतानमतयः वचसां प्रवाहैः नाराधितुं पुरुगुणैः अधुनापि पिप्रुः किं तोष्टुमर्हति समे हरिरुग्रजातेः ब्रह्मादयः सुरगणा मुनयोऽथ सिद्धाः
सत्त्वैकतानमतयो वचसां प्रवाहैः सत्त्वैकतानमतयो वचसां प्रवाहैः सत्त्वैकतानमतयो वचसां प्रवाहैः नाराधितुं पुरुगुणैरधुनापि पिप्रुः नाराधितुं पुरुगुणैरधुनापि पिप्रुः नाराधितुं पुरुगुणैरधुनापि पिप्रुः किन्तोष्टुमर्हति समे हरिरुग्रजातेः किं तोष्टुमर्हति समे हरिरुग्रजातेः किं तोष्टुमर्हति समे हरिरुग्रजातेः फ्रॉम प्रह्लाद उवाच फुल श्लोक प्रह्लाद उवाच ब्रह्मादयः सुरगणा मुनयोऽथ सिद्धाः सत्त्वैकतानमतयो वचसां प्रवाहैः नाराधितुं पुरुगुणैरधुनापि पिप्रुः किं तोष्टुमर्हति समे हरिरुग्रजातेः नेक्स्ट मन्ये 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 धनाभिजन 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 रूपतपः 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 श्रुतौजः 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 तेजः प्रभाव तेजः प्रभाव तेजः प्रभाव बलपौरुष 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 बुद्धियोगाः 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 नाराधनाय हि नाराधनाय हि नाराधनाय हि भवन्ति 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 परस्य पुंसः परस्य पुंसः परस्य पुंसः भक्त्या तुतोष भक्त्या तुतोष भक्त्या तुतोष भगवान् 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 गजयूथपाय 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 मन्ये धनाभिजन मन्येद मन्ये धनाभिजन मन्ये धनाभिजन रूपतपश्रुतौजः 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 तेजः प्रभावबल तेजः प्रभावबल तेजः प्रभावबल पौरुषबुद्धियोगाः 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 नाराधनाय हि भवन्ति नाराधनाय हि भवन्ति नाराधनाय हि भवन्ति परस्य पुंसः परस्य पुंसः परस्य पुंसः भक्त्या तुतोष भगवान् भक्त्या तुतोष भगवान् भक्त्या
तुतोष भगवान् गजयूथपाय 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 मन्ये धनाभिजनरूपतपश्रुतौजः मन्ये धनाभिजनरूपतपश्रुतौजः मन्ये धनाभिजनरूपतपश्रुतौजः रूपतपश्रुतौजस्तेजः प्रभाव रूपतपश्रुतौजस्तेजः प्रभाव रूपतपश्रुतौजस्तेजः प्रभाव बलपौरुष तेजः प्रभाव बलपौरुषबुद्धियोगाः तेजः प्रभाव बलपूरुषबुद्धियोगाः तेजः प्रभाव बलपौरुषबुद्धियोगाः मन्ये धनाभिजनरूपतपश्रुतौजस्तेजः प्रभाव बलपौरुषबुद्धियोगाः मन्ये धनाभिजनरूपतपश्रुतौजस्तेजः प्रभाव बलपौरुषबुद्धियोगाः मन्ये धनाभिजनरूपतपश्रुतौजस्तेजः प्रभाव बलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति नाराधनाय हि भवन्ति नाराधनाय हि भवन्ति परस्य पुंसः परस्य पुंसः परस्य पुंसः नाराधनाय हि भवन्ति परस्य पुंसः नाराधनाय हि भवन्ति परस्य पुंसः नाराधनाय हि भवन्ति परस्य पुंसः भक्त्या तुतोष भगवान् गजयूथपाय भक्त्या तुतोष भगवान् गजयूथपाय भक्त्या तुतोष भगवान् गजयूथपाय Now recite the whole verse. मन्ये धनाभिजनरूपतपश्रुतौजस्तेजः प्रभाव बलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसः भक्त्या तुतोष भगवान् गजयूथपाय Next verse. विप्रात् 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 द्विषड्गुणयुतात् द्विषद्गुणयुतात् द्विषद्गुणयुतात् अरविन्दनाभ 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 पादारविन्द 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 विमुखात् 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 श्वपचम् श्वपचं श्वपचं वरिष्ठम् वरिष्ठं वरिष्ठं मन्ये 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 तदर्पितमनः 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 वचने हितार्थ वचने हितार्थ वचने हितार्थ प्राणं पुनाति प्राणं पुनाति प्राणं पुनाति सकुलं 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 न तु भूरिमानः न तु भूरिमानः न तु भूरिमानः
विप्राद्विषड्गुणयुतात् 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 अरविन्दनाभपादारविन्द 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 पादारविन्दविमुखात् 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 विमुखाच्छ्वपचं वरिष्ठम् विमुखाच्छ्वपचं वरिष्ठं विमुखाच्छ्वपचं वरिष्ठं पादारविन्दविमुखाच्छ्वपचं वरिष्ठम् पादारविन्दविमुखाच्छ्वपचं वरिष्ठं पादारविन्दविमुखाच्छ्वपचं वरिष्ठं मन्ये तदर्पितमनोवचने हितार्थ मन्ये तदर्पितमनोवचने हितार्थ मन्ये तदर्पितमनोवचने हितार्थ वचने हितार्थप्राणं पुनाति वचने हितार्थप्राणं पुनाति वचने हितार्थप्राणं पुनाति सकुलं न तु भूरिमानः सकुलं न तु भूरिमानः सकुलं न तु भूरिमानः विप्राद्विषड्गुणयुतादरविन्दनाभ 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 पादारविन्दविमुखाच्छ्वपचं वरिष्ठम् पादारविन्दविमुखाच्छ्वपचं वरिष्ठं पादारविन्दविमुखाच्छ्वपचं वरिष्ठं विप्राद्विषड्गुणयुतादरविन्दनाभपादारविन्दविमुखाच्छ्वपचं वरिष्ठम् विप्राद्विषड्गुणयुतादरविन्दनाभपादारविन्दविमुखाच्छ्वपचं वरिष्ठं विप्राद्विषड्गुणयुतादरविन्दनाभपादारविन्दविमुखाच्छ्वपचं वरिष्ठं Once more in Vipradvishadguna, there should be Ditva there. There are two dakaras. Vipradvishadguna. विप्राद्विषड्गुणयुतादरविन्दनाभपादारविन्दविमुखाच्छ्वपचं वरिष्ठं मन्ये तदर्पितमनोवचने हितार्थ मन्ये तदर्पितमनोवचने हितार्थ मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः प्राणं पुनाति सकुलं न तु भूरिमानः प्राणं पुनाति सकुलं न तु भूरिमानः मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति सकुलं न तु भूरिमानः Whole verse.
प्राद्विषद्गुणयुतादरविन्दनाभपादारविन्दविमुखाच्छ्वपचं वरिष्ठं मन्ये तदर्पितमनो वचने हितार्थप्राणं पुनाति सकुलन्न तु भूरिमाणः नैवात्मनः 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 प्रभुरयं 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 निजलाभपूर्णः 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 मानञ्जनात् मानं जनात मानं जनात अविदुषः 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 करुणो वृणीते करुणो वृणीते करुणो वृणीते यद्यज्जनः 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 भगवते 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 विदधीतमानं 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 तच्चात्मने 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 प्रतिमुखस्य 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 यथा मुखश्रीः यथा मुखश्रीः यथा मुखश्रीः नैवात्मनः प्रभुरयम् नैवात्मनः प्रभुरयं नैवात्मनः प्रभुरयं निजलाभपूर्णः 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 मानञ्जनादविदुषः मानं जनादविदुषः मानं जनादविदुषः करुणो वृणीते करुणो वृणीते करुणो वृणीते यद्यज्जनो भगवते यद्यज्जनो भगवते यद्यज्जनो भगवते विदधीतमानं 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 तच्चात्मने प्रतिमुखस्य तच्चात्मने प्रतिमुखस्य तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः यथा मुखश्रीः यथा मुखश्रीः नैवात्मनः प्रभुरयन्निजलाभपूर्णः नैवात्मनः प्रभुरयं निजलाभपूर्णः नैवात्मनः प्रभुरयं निजलाभपूर्णः मानञ्जनादविदुषः करुणो वृणीते मानञ्जनादविदुषः करुणो वृणीते मानञ्जनादविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानम् यद्यज्जनो भगवते विदधीतमानं यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः. When you say tachatmane, ne should be dirgha and then pra should have dvitva. Tachatmane प्रतिमुखस्य यथा मुखश्रीः तच्चात्मने
प्रतिमुखस्य यथा मुखश्रीः Full shloka. नैवात्मनः प्रभुरयं निजलाभपूर्णे पूर्णः मानञ्जनादविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः. Whole verse again. नैवात्मनः प्रभुरयं निजलाभपूर्णः मानं जनादविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः. Good. So we have learned 4 verses of Prashasthuti today.